श्री गुरुभ्यो नमः। हरिः ओम्। आहिताग्निश्चेदुपतपेत् प्राच्यामुदीच्याम पराजितायां वादिश्युतपस्येद् ग्रामकामा अग्नय इत्युदाहरन्त्याशं सन्त एनं ग्राममाजिकमिषन्तो गदं कुर्युरिति हविज्ञायते गदः सोमेन पशुनेष्ट्येष्ट्वावस्येद् निष्ट्वाव संस्थिते भूमिभागं खानयेद् दक्षिणपूर्वस्यां दिशि दक्षिणापरस्यां वा दक्षिणाप्रवणं प्राग् दक्षिणाप्रवणं वा प्रत्यग्दक्षिणाप्रवणमित्येके यावानूर्ध्वबाहुकःपुरुषस्तावदायामं व्याममात्रं तिर्यग्वितस्यर्वागभित आकाशं श्मशानं बहुलौषधिकं कण्टकिक्षीर्णस्विति यथोक्तं पुरस्ताद्यत्र सर्वत आपप्रस्यन्देरन्नेतदादहनस्य लक्षणं श्मशानस्य केशश्मश्रुलोमनखानीत्युक्तं पुरस्ताद्विगुल्फं बर्हिराज्यञ्च दधन्यत्र सर्पिरानयन् येतत्पित्र्यं पृषदाज्यम्। अथैतान् दिशमग्नीन् नयन्ति यज्ञपात्राणि चान्वञ्चं प्रेतमयुजो मिथुना प्रवेशः पीठचक्रेण गो युक्ते नेत्येकेऽनुस्तरणीङ्गामजाम् वैकवर्णां कृष्णामेके सव्ये बाहू बध्वानुसङ्कालयन्त्यन्वञ्चो मात्या अधो निवीताः प्रवृत्तशिखा ज्येष्ठप्रथमाः कनिष्ठचकन्याः प्राप्यैवं भूमिभागम् गर्तोदकेन शमीशाखया त्रिः प्रसव्यमायतनं परिव्रजन् प्रोक्षत्यपेतवीत विचसर्पतात इति दक्षिणपूर्व उद्धृतान्त आह्वनीयन्निदधात्युत्तरपश्चिमे गार्हपत्यं दक्षिणपश्चिमे दक्षिणमथैनमन्तर्वेदीध्मचित्तिञ्चिनोति यो जानाति तस्मिन् बर्हिरास्तीर्य कृष्णाजिनं चोत्तरलोम तस्मिन् प्रेतं संवेशयन्त्युत्तरेण गार्हपत्यं हृत्वा हवनीयमभिशिरसमुत्तरतः पत्नीं धनुश्च क्षत्रियायतामुत्थापयेद्देवरः पतिस्थानीयोऽन्तेवासी जरद्दासो वो दीर्ष्वनार्यभिजीवलोकमिति कर्ता वृषले चपेद्धनुर्हस्तादातदानो मृतस्येति धनुरुक्तं वृषलेधिच्चं कृत्वा सञ्चितिमचित्वा संशीर्यानुप्रहरेत। अथैतानि पात्राणि यो जपेत् दक्षिणे हस्ते चुहूं सव्य उपभृतं दक्षिणे पार्श्वे स्फ्यं सव्येऽग्निहोत्र हवणीमुरसिध्रुवां शिरसि कपालानि दत्सुग्रावणो नासिकयोऽश्रुवौ भित्त्वा चैकं कर्णयोः प्रा शित्रहरणे भित्त्वा चैकमुदरे पात्रीं समवत्तधानं च चमसमुपस्थे शम्यामरणी ऊर्ध्वोरुलूखलमुसले चङ्खयोः पादयोश्चूर्पे छित्त्वा चैकमासे च नवन्ती पृषदाच्यं पूरयन्त्यमा पुत्रो दृशदुपले कुरुवीतलौहाय सञ्चकौ लालमनुस्तरण्या वपामुत्खिद्य शिरोमुखं प्रच्छादयेदग्नेर्वर्मपरिगोभिर् व्ययस्वेति वृक्का उद्धृत्य पाण्योरादध्यादतिद्रवसारमेयौ श्वानाभिति दक्षिणे दक्षिणं सव्ये सव्यं हृदये हृदयं पिण्ड्यौ चैके वृक्कापचार इत्येके सर्वाङ्यथाङ्गं विनिक्षिप्य चर्मणा प्रच्छाद्ये ममग्ने चमसं मा विचिह्वर इति प्रणीता प्रणयनमनुमन्त्रयते सव्यञ्जान्वाच्चदवाच्चाहुतीर्जुहुयादग्नये स्वाहा कामय स्वाहा लोकाय स्वाहानुमतये स्वाहेति पञ्चमीमुरसि प्रेतस्यास्माद्वै त्वमजा यथा अयं त्वदधिजायतामसौ स्वर्गाय लोकाय स्वाहेति। प्रेष्यति युगपदग्नीन् प्रज्वालयतेत्याहवनीयश्चेत् पूर्वं प्राप्नुयात् स्वर्गलोक एनं प्रापदिति विद्याद्रात्स्यत्यसावमुत्रैवमयमस्मिन्निति पुत्रो गार्हपत्यश्चेत्पूर्वं प्राप्नुयादन्तरिक्षलोक एनं प्रापदिति विद्याद्रात्स्यत्यसावमुत्रैवमयमस्मिन्निति पुत्रो दक्षिणाग्निश्चेत्पूर्वं प्राप्नुयान् मनुष्यलोक एनं प्रापदिति विद्याद्रात्स्यत्यसावमुत्रै वमयमस्मिन्निति पुत्रो युगपत्प्राप्तौ परामृद्धिं वदन्ति तन्दह्यमान मनुमन्त्रयते प्रेहि प्रेहि पतिभिः पूर्वेभिरिति समानं स एवं विदादह्यमानः सहैव धूमेन स्वर्गं लोकमेतीति विज्ञायत उत्तरपुरस्तादाहवनीयस्य चानुमात्रं गर्तं खात्वावकाम्
शीपालमित्यवधापयेत् ततो हवा एष निष्क्रम्य सहैव धूमेन स्वर्गं लोकमेतीति विज्ञायत इमे जीवा विमृतैरावृत्रन्निति सव्यावृतो व्रजन्त्यनवेक्षमाणा यत्रोदकमवहद्भवति तत्प्राप्य सकृदुन् मृज्यैकाञ्जलिमुत्सृज्य तस्य गोत्रन्नाम च गृहीत्वोत्तीर्यान्यानिवासांसि परिधाय सहृदेनान् पीड्योदग्दशानि विसृज्या सत आनक्षत्रदर्शनादादित्यस्य वा दर्शने प्रविशेयुः कनिष्ठप्रथमा ज्येष्ठ च घन्याः प्राप्यागारमश्मानमग्निं गोमयमक्षताम् स्थिलानप उपस्पृशन्ति नैतस्यां रात्र्यामन्नं पचेरन् क्रीतोत्पन्नेन वा वरतेरन् त्रिरात्रमक्षारालवणाशिनः स्युर्द्वादशरात्रं वा महागुरुषुदानाध्ययने वर्चयेरन् दशाहंसपिण्डेषु गुरौ चासपिण्डे प्रत्तासु च स्त्रीषु त्रिरात्रमितरेषु वा वार्येषु ज्ञातौ चासपिण्डे प्रत्तासु च स्त्रीष्वदन्तजाते परिजाते चैकाहंस ब्रह्मचारिणि समानग्रामीये च श्रोत्रिये सञ्चयनमूर्ध्वन्दशम्याः कृष्णपक्षस्य युजास्वेकनक्षत्रे लक्षणे कुम्भे पुमां समलक्षणायां श्रियमयुजो मिथुनाः प्रवयसः क्षीरोदकेन शमीशाखया त्रिप्रसव्यमायतनं परिव्रजन् प्रोक्षति शीतिके शीतिकावतीत्यङ्गुष्ठोपकनिष्ठिकाभ्यामेकैकमस्थ्यसंह्रादयन्तो वदध्युः पादौ पूर्वं शिर उत्तरम् सुसञ्चितं सञ्चित्य पवनेन सम्पूर्य यत्र सर्वत आपो नाभिस्यन्देरन्नन्या वर्षाभ्यस्तत्र गर्ते वदध्यो रूपसर्पमातरं भूमिमेतामित्युत्तरयापां सूनवकिरे दवकीर्योत्तरामुत्ते स्तभ्नामीति कपालेनापि धाय थानवेक्षन् प्रत्याव्रज्याप उपस्पृश्य श्राद्धमस्मै दद्युः गुरुणाभिमृता अन्यतो वा पक्षीयमाणा अमावास्यायां शान्तिकर्म कुरु वीरन् पुरोदयादग्निं सह भस्मानं सहायतनं दक्षिणाहरेयुः क्रव्यादमग्निं प्रहिणोमि दूरमित्यर्धर्चे नतं चतुष्पथेऽन्युप्ययत्र वा त्रिः प्रसव्यं पर्यन्ति सव्यैः पाणिभिः सव्यानूरूनाघ्नाना अथानवेक्षन् प्रत्याव्रज्याप उपस्पृश्य केशश्मश्रुलो मनखानि वापयित्वो पकल्पयीरन्नवान्मणिकान् कुम्भाना च मनीयांश्च शमी सुमनो मालिनः शमीमयमिध्वं शमीमय्यावरणी परिधींश्च नडुहङ्गोमयं चरम च नवनीतमश्मानं यावत्यो युवतयस्तावन्ति कुशपिञ्चुहुलान्यग्निवेलायामग्निं च नये दिहैवायमितरो जातवेदा इत्यर्धर्चे न तन्दीपयमाना आसत आशान्तरात्रादायुष्मतां कथा कीर्तयन्तो माङ्गल्यानीतिहासपुराणानीत्याख्यापयमाना उपरतेषु शब्देषु सम्प्रविष्टे शुवागृहन्निवेशनं वा दक्षिणाद्वारपक्षात् प्रक्रम्याविच्छिन्नामुदकधारां हरे तन्तुं तन्वन्द्रजसोभानुमन्विहीत्योत्तरस्मादथाग्निमुपसमाधाय पश्चादस्य नडुहञ्चरमास्तीर्यप्राग्रीवमुत्तरलोम तस्मिन्नमात्यानारोहयेदारोहतायुर्जरसंवृणाना इतीमं जीवेभ्यः परिधिं दधामीति परिधिं परिदध्यादन्तरमृत्युं दधता पर्वतेनेत्यश्मानमुत्तरतोऽग्नेः कृत्वा परं मृत्यो अनुहि पन्थामिति चतस्रुभिः प्रत्यर्चं हुत्वा यथाहान्यनुपूर्वं भवन्तीत्यमात्यानीक्षेतु युवतयः पृथक् पाणिभ्यां दर्भतरुणकैर्नवनीतेन चाङ्गुष्ठोपकनिष्ठिकाभ्यामक्षिणी आञ्जपराञ्चो विसृजेयुरिमा नारीरविधवा सुपत्नीरित्यम् च न ईक्षेताश्मन्वन्तीरीयते संरभध्वमित्यश्मानं कर्ता प्रथमोऽभिमृशे तथा पराजितायान्दिश्यवस्थायाग्निना नडुहे न गोमये न चाविच्छिन्नया चोदकधारया पोहिष्ठामयो भुव इति तृचेन परिमेगामनेशतेति परिक्रामत्सुजपोत्पिङ्गलो नडवान् परिणेयस्यादित्युदाहरन् यथोपविशन्त्यत्राभिरंस्यमाना भवन्त्यहतेन वा ससा प्रच्छाद्या सते स्वपन्त ओदयादुदित आदित्ये सौर्याणि स्वस्तयनानि च पित्वान्नं संस्कृत्य
पनश्शोषिचदघमिति प्रत्यरुचं हुत्वा ब्राह्मणान् भोजयित्वा स्वस्तिगनं वाचयितगौ कंसो हतं वा सश्च दक्षिणा। अथातः पार्वणे श्राद्धे काम्य आभ्युदैक एकोद्दिष्टे वा ब्राह्मणान् श्रुतशीलवृत्तसम्पन्नानेकेन वा काले ज्ञापितान् स्नातान् कृतपच्छौ चानाचान्तानुदङ्मुखान् पितृवदुपवेश्यै कैकमेकैकस्य द्वौ द्वौ त्रीन् श्रीन् वा वृद्धौ फलभूयस्त्वन्नत्वे वैकं सर्वेषां काममनाद्ये पिण्डैर्व्याख्यातमपःप्रदाय दर्भान् विगुणभुग्नाना सनम्प्रदायापःप्रदाय तैजसाश्ममयमृन्मयेषु त्रिषु पात्रेष्वेकद्रव्येषु वा दर्भान्तर्हितेष्वपहासिच्च शन्नो देवीरभिष्टय इत्यनुमन्त्रिता सुतिलानावपतीतिलोऽसि सोमदेवत्योगो सवेदेव निर्मितः प्रत्नवद्भिः प्रत्तस्वधया पितॄनिमान् लोकान् प्रीणया हि न स्वधानम इति प्रसव्येनेतरपाण्यङ्गुष्ठान्तरेणोपवीतित्वा दक्षिणेन वासव्योपगृहीतेन पितरिदन्ते अर्घ्यं पितामहे दन्ते अर्घ्यं प्रपितामहे दन्ते अर्घ्यमित्यपूर्वन्ताः प्रतिग्राहयिष्यन् सकृत् सकृत् स्वधा अर्घ्य इति प्रसृष्टा अनुमन्त्रयेत या दिव्या आपः पृथिवी संबभूवुर्या अन्तरिक्षा उतपार्थिवीर्याः हिरण्यवर्णा यज्ञिया स्थान आपश्यं स्योना भवन्त्विति संस्रवान् समवनीयताभिरद्भिः पुत्रकामो मुखमनक्ति नोद्धरेत् प्रथमं पात्रं पितॄणामर्घ्यपातितम् आवृतास्तत्र तिष्ठन्ति पितरश्चौ नको ब्रवीत उद्धरेद्यदि चेत् पात्रं विवृतं वा यदा भवेत् तदा सुरं भवेच्छ्राद्धं क्रुद्धैः पितृगणैर्गतैरिति। एतस्मिन् काले गन्धमाल्यधूपदीपाच्छादनानां प्रदानमुद्धृत्य घृताक्तमन्नमनुज्ञापयत्यग्नौ करिष्ये करवै करवाणीति वा प्रत्यभ्यनुज्ञाक्रियतां कुरुष्व कुरुवित्यथाग्नौ चुहोति यथोक्तं पुरस्तादभ्यनुज्ञायां पाणिष्वेव वा अग्निमुखा वै देवाः पाणिमुखाः पितर इति हि ब्राह्मणं यदि पाणिष्वाचान्ते शुवन्यदन्नमनुदिशत्यन्नमन्ने सृष्टं दत्तमृध्नुकमिति तृप्तान् ज्ञात्वा मधुमती श्रावये दक्षन्नमी मदन्तेति च सम्पन्नमिति पृष्ट्वा यद्यदन्नमुपभुक्तं तत्तत्स्थालीपाकेन सह पिण्डार्थमुद्धृत्य शेषं निवेदये दभिमतेऽनुमते वा भुक्तवत्स्वनाचान्तेषु पिण्डान्निदध्यादाचान्तेष्वेके प्रकीर्यान्नमुपवीयों स्वधोच्यतामिति विसृजेदस्तु स्वधेति वा। अथ शूलगवशरदि वसन्ते वार्द्रया श्रेष्ठां स्वस्य यूथस्य कुष्ठिपृषत्कल्माशमित्येके कामं कृष्णमालोहवांश्चेद्व्रीह्यवमतीभिरद्भिरभिषिच्य शिरस्त आभसतो रुद्राय महादेवाय जुष्टो वर्धस्वेति तं वर्धयेत् सम्पन्नदन्तमृषभं वा यज्ञायान्दिश्यसन्दर्शने ग्रामादूर्ध्वमर्धरात्रादुदित इत्येके वैद्यञ्चरित्रवन्तं ब्रह्माणमुपवेश्य सपलाशामार्द्रशाखायूपन्निखाय व्रदत्यौ कुशरज्जूवारशने अन्यतरया यूपं परिवीयान्यतरयार्धशिरसि पशुं बद्ध्वा यूपे रशनायां वा न्यूनक्ति यस्मै नमस्तस्मै त्वादिष्टन्यूनज्मीति प्रोक्षणादिसमानं पशुना विशेषान् वक्षामः पात्र्या पलाशे न वा वपाञ्जुहुयादिति हविज्ञायते हराय मृडाय शरवाय शिवाय भवाय महादेवायोग्राय भीमाय पशुपतये रुद्राय शङ्करायेशानाय स्वाहेति षड्भिर्वोत्तरे रुद्राय स्वाहेति वा चतसृषु चतसृषु कुशसूनासु चतसृषु दिक्षु बलिं हरेद्यास्ते रुद्रपूर्वस्यां दिशि सेनास्ताभ्य एनन्नमस्ते अस्तु मामाहिंसीरित्येवं प्रतिदिशन्त्वा देशनं चतुर्भिः सूक्तैश्चतस्रो दिश उपतिष्ठेत कद्रुद्राये मा रुद्रायाते पितरिमा रुद्राय स्थिरधन्वन इति सर्वरुद्रयज्ञेषु दिशामुपस्थानं तुषान् फलीकरणांशबुच्छञ्चरमशिरः।
पादानि त्यग्नावनु प्रहरेद् भोगं चर्मणा कुर्वीते तिशां वत्य उत्तरतोग्नेर्दर्भवीता सुकुशसूना सुवाशोणितन्निनयेच्छ्वासिनीर्घोषिणीर्विचिन्वती समश्नुती सर्पा एतद्वो ने नवः प्रीणा यथोदङ्गावृत्यश्वासिनीर्घोषिणीर्विचिन्वती समश्नुती सर्पा यद्धोत्र तद्धरध्वमिति सर्पेभ्यो यत्तत्र सृगुवध्यं वा वसृतं भवन्ति तद्धरन्ति सर्पाः सर्वाणि हवा अस्य नामधेयानि सर्पाः सेनाः सर्वाण्यच्छ्रीयणानि त्येवं विद्यजमानं प्रीणाति नास्य ब्रुवाणञ्च न हि नस्तीति विज्ञायते नास्य प्राश्नीयान्नास्य ग्राममाहरेयुरभिमारुको हैषदेव प्रजा भवतीत्यमात्यानन्ततः प्रतिषेधयेन्नियोगात्तु प्राश्नीयात् स्वस्तेन इति स एष शूलगवो धन्यो लोक्यः पुण्यः पुत्र्यः पशव्यायुष्यो यशस्य इष्ट्वान्यमुत्सृजेन्नानुत्सृष्टस्यान्महापशुर्भवतीति विज्ञायते शन्तातीयञ्जपन् गृहानियात् पशूनामुपताप एतमेव देवं मध्ये गोष्ठस्य यजेतस्थालीपाकं सर्वहुतं बर्हिराज्यञ्चानुप्रहृत्य धूमतोगा आनयेच्छन्तातीयं जपन् पशूनां मध्यमियान् मध्यमियान् नमः शौनकाय नमः शौनकाय इत्याश्वलाय न गृह्यसूत्रे चतुर्थोऽध्यायः हरिः ॐ।